अस्माकं प्रधानमंत्री श्री नरेंद्र मोदी महोदयः लक्षकण्ठगीता पठन संदर्भे आगताः। नरेंद्र मोदी महोदयः अर्जुन इव, अर्जुनः इंद्रावतारः। श्रीमध्वाचार्याः वदन्ति अर्जुने नरावेशः वर्तते। अतः नरेंद्र शब्दस्य अर्थः साक्षात् अर्जुनः। यत्र गीता प्रचलति तत्र अर्जुनः आगतः। अतः अर्जुन आगमनेन अस्माकं लक्षकण्ठगीता समर्पणं संपूर्णम् इति वयं भावयामः। नरेंद्र मोदी महोदयः 14 वर्षानन्तरम् अत्र आगताः। तन्मध्ये राममन्दिरनिर्माणं कृत्वा आगताः। यथा श्रीरामः 14 वर्षानन्तरम् अयोध्यां प्रति आगतवान्, तद्वत् 14 वर्षानन्तरम् अस्माकं नरेंद्र महोदयः अत्र श्रीरामराज्यस्थापनार्थम् आगताः।